जय श्री हरि, हर हर महादेव। ब्लॉग विथ आशीष में आपका स्वागत है। वीडियो अच्छा लगे तो लाइक कीजिएगा और चैनल को सब्सक्राइब जरूर कीजिएगा। हर हर महादेव। श्री मृत्युंजय स्तोत्रम। रत्न सानुसरासनम राजताद्रिशृंगनिकेतनम सिंजिनीकृत पन्नगेश्वर माच्युतानल सायकम छिद्र क्षिप्रदग्ध पुरत्रयं त्रिदशाल यैर्विवन्दितं चंद्रशेखरमासरे मम किं करिष्यति व्ययमः। पंचपाद पुष्पगंध पादाम्बुज द्वैशोभितं भाललोचन जात पावक दग्ध मन्मथ विग्रहं भस्मदिग्ध कलेबरं भवनाशिनं भवमव्ययं चंद्रशेखरमाश्रये मम किं करिष्यति व्ययमः। मत वारण मुख्य चर्म कृतोत्तरीय मनोहरं पंकजासन पद्मलोचन पूजितांगद्रिसरोरुहं देव सिद्ध तरंगिणी कर सिक्त शीत जटाधरं चंद्रशेखरमाश्रये मम किं करिष्यति व्ययमः। कुंडलीकृत कुंडलीश्वर कुंडलं वृषवाहनं नारदादि मुनीश्वर अस्तुत वैभवं भुवनेश्वरम् अंधकांत कमाश्रिता मरपादपं समानान्तकं चंद्रशेखरमाश्रये मम किं करिष्यति व्ययमः। यक्षराज सखं भगाक्षिहरं भुजांग विभूषणं शैलराजसुता पारिस कृत चारु वाम कलेवरम् छेडनीलगलं परस्वदधारिणं मृगधारिणं चंद्रशेखरं माश्रये मम किं करिष्यति व्ययमः। भेकजं भवरोगिणा मखिलापादं पहारिणं दक्षयज्ञ विनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्ति मुक्ति फलप्रदं निखिलाद संग निर्वहणं चंद्रशेखरमाश्रये मम किं करिष्यति व्ययमः। भक्तवत्सलमार्चतं निधिमक्ष्यं हरिदम्बरं सर्वभूतपतिं परात् परमप्रमेय मनुसपम् परात् परमप्रमेय मनुपमं भूमि बारिन भोहु तासन सोमपालित स्वाकृतिं चंद्रशेखरमाश्रये मम किं करिष्यति व्ययमः। विश्वसृष्टि विधायिनं पुनरेव पालन तत्परं संहरन्ति मथं प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूथ समावृतं चंद्रशेखरमाश्रये मम किं करिष्यति व्ययमः। रुद्रं पशुपतिं स्थानं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्यु करिष्यति। कालकण्ठं कलामूर्ति कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्यु करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निरूपद्रवं नमामि शिरसा देवं किं नो मृत्यु करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्यु करिष्यति। देवदेवं जगन्नाथं। देवेशमृषभध्वजं नमामि शिरसा देवं किं नो मृत्यो करिष्यति। अनन्तमव्ययं सन्तमक्षमलाधरं हरं नमामि शिरसा देवं किं नो मृत्यो करिष्यति। आनन्दं परमं नित्यं कैवल्यपदकारणं नमामि शिरसा देवं किं नो मृत्यो करिष्यति। स्वर्गापावर्गदातारं सृष्टिस्थित्यन्तिकारिणीं नमामि शिरसा देवं किं नो मृत्यु करिष्यति। इति श्री पद्म पुराण अंतर्गत उत्तरखंडम श्री मृत्युंजय स्तोत्रम संपूर्णम। हर हर महादेव, हर हर महादेव। जय श्री मृत्युंजय महादेव, जय श्री मृत्युंजय महादेव। मंगलम भगवान शंभु, मंगलम ऋषभध्वज, मंगलम पार्वतीनाथो, मंगलाय तनोहरि। सर्व मंगल मंगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते, नारायणी नमोस्तुते। वीडियो अच्छा लगे तो लाइक कीजिएगा और चैनल को सब्सक्राइब जरूर कीजिएगा। पार्वती पति महादेव श्री मृत्युंजय महादेव आप सभी का हमेशा कल्याण करते रहें। हर हर महादेव, हर हर शंभो। ओम नमो भगवते रुद्राय नमः। ओम नमो भगवते रुद्राय नमः। ओम नमो भगवते रुद्राय नमः। ओम श्री इंद्रादि तस्तिकपाले भ्यो नमः।